श्रीदेवी स्कन्दमाता स्तोत्रम्। ॐ स्कन्दमातायै नमः। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितों पञ्चं दुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहराम्। शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुच्चितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृण्डवृन्दमज्जुलां प्रजायिनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ॐ ऐं बीजलिकां देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हूं ऐं देवी परवस्या पातु सर्वदा। सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाडवाडामृते हुं फट् बीजसमन्विता। उत्तरस्या तथाग्ने च वारुणे नैऋते अवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितों पञ्चं दुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण। उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहराम्। शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुच्चितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृण्डवृन्दमज्जुलां प्रजायिनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ॐ ऐं बीजलिकां देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हूं ऐं देवी परवस्या पातु सर्वदा। सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाडवाडामृते हुं फट् बीजसमन्विता। उत्तरस्या तथाग्ने च वारुणे नैऋते अवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितों पञ्चं दुर्गा त्रिनेत्रां अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहराम्। शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां। सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुच्चिताम् नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणाम् सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृण्डवृन्दमज्जुलां प्रजायिनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ॐ ऐं बीजलिकां देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हूं ऐं देवी परवस्या पातु सर्वदा सर्वांगं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाडवाडामृते हुं फट् बीजसमन्विता उत्तरस्या तथाग्ने च वारुणे नैऋते अवतु। इन्द्राणी भैरवी चैव सितांगी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितों पञ्चं दुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां। शिवा प्रभा समुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुच्चितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृण्डवृन्दमज्जुलां प्रजायिनीं प्रजावती नमामि मातरं सतीम्। स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम्। अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदाम्। पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चिताम्। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ॐ ऐं बीजलिकां देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हूं ऐं देवी परवस्या पातु सर्वदा। सर्वांगं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाडवाडामृते हुं फट् बीजसमन्विता। उत्तरस्या तथाग्ने च वारुणे नैऋते अवतु। इन्द्राणी भैरवी चैव सितांगी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। सिंहासनगता नित्यं पद्माञ्चितकरद्वया। शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितों पञ्चं दुर्गा त्रिनेत्राम्। अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं। प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां। कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं। नमामि स्कन्दमाता स्कन्दधारिणीं। समग्रतत्त्वसागरं पारपारगहरां। शिवाप्रभा समुज्ज्वलां स्फुच्छशागशेखरां। ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां। महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां। सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम्। अतर्क्यरोचिरुविजां विकारदोषवर्जितां। मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुच्चितां। नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां। सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां। सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं। शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं। तमोऽन्धकारयामिनीं शिवस्वभावकामिनीं। सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां। सुशुद्धकालकन्दला सुभृण्डवृन्दमज्जुलां। प्रजायिनीं प्रजावती नमामि मातरं सतीम्। स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम्। अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदाम्। पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चिताम्। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ॐ ऐं बीजलिकां देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हूं ऐं देवी परवस्या पातु सर्वदा। सर्वांगं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाडवाडामृते हुं फट् बीजसमन्विता। उत्तरस्या तथाग्ने च वारुणे नैऋते अवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितों पञ्चं दुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां। शिवाप्रभा समुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुच्चितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृण्डवृन्दमज्जुलां प्रजायिनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ॐ ऐं बीजलिकां देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हूं ऐं देवी परवस्या पातु सर्वदा। सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाडवाडामृते हुं फट् बीजसमन्विता। उत्तरस्या तथाग्ने च वारुणे नैऋते अवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितों पञ्चं दुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहराम्। शिवाप्रभा समुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुच्चितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृण्डवृन्दमज्जुलां प्रजायिनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम्। ॐ ऐं बीजलिकां देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हूं ऐं देवी परवस्या पातु सर्वदा। सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाडवाडामृते हुं फट् बीजसमन्विता। उत्तरस्या तथाग्ने च वारुणे नैऋते अवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं धवलवर्णा विशुद्धचक्रस्थितों पञ्चं दुर्गा त्रिनेत्राम् अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहराम्। शिवा प्रभा समुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुच्चितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृण्डवृन्दमज्जुलां प्रजायिनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ॐ ऐं बीजलिकां देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हूं ऐं देवी परवस्या पातु सर्वदा। सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाडवाडामृते हुं फट् बीजसमन्विता। उत्तरस्या तथाग्ने च वारुणे नैऋते अवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। सिंहासनगता नित्यं पद्माञ्चितकरद्वया। शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितों पञ्चं दुर्गा त्रिनेत्राम्। अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं। प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां। कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं। नमामि स्कन्दमाता स्कन्दधारिणीं। समग्रतत्त्वसागरं पारपारगहरां। शिवा प्रभा समुज्ज्वलां स्फुच्छशागशेखरां। ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां। महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां। सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम्। अतर्क्यरोचिरुविजां विकारदोषवर्जितां। मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुच्चितां। नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां। सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां। सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं। शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं। तमोन्धकारयामिनीं शिवस्वभावकामिनीम्। सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दलासुभृण्डवृन्दमज्जुलां प्रजायिनीं प्रजावती नमामि मातरं सतीम्। स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चिताम्। जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम्। ॐ ऐं बीजलिकां देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हूं ऐं देवी परवस्या पातु सर्वदा। सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाडवाडामृते हुं फट् बीजसमन्विता। उत्तरस्या तथाग्ने च वारुणे नैऋते अवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। सिंहासनगता नित्यं पद्माञ्चितकरद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितों पञ्चं दुर्गा त्रिनेत्रां अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहराम्। शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम्। अतर्क्यरोचिरुविजां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुच्चितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं। सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां सुशुद्धकालकन्दलासुभृण्डवृन्दमज्जुलां प्रजायिनीं प्रजावती नमामि मातरं सतीम्। स्वकर्मकारणे गतिं हरिप्रया च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम्। ॐ ऐं बीजलिकां देवी पदयुग्मधरा परा हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हूं ऐं देवी परवस्या पातु सर्वदा। सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाडवाडामृते हुं फट् बीजसमन्विता। उत्तरस्या तथाग्ने च वारुणे नैऋते अवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। सिंहासनगता नित्यं पद्माञ्चितकरद्वया। शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी। या देवी सर्वभूतेषु मा स्कन्दमाता रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां। सिंहरूढा चतुर्भुजा स्कन्दमाता यशस्विनीं। धवलवर्णा विशुद्धचक्रस्थितों पञ्चं दुर्गा त्रिनेत्राम्। अभयपद्मयुग्मकरां दक्षिण उरुपुत्रधरां भजे। पटाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां। मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलधारिणीं। प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां पीनपयोधरां। कमनीयां लावण्यां चारुत्रिवलीनितम्बनीं। नमामि स्कन्दमाता स्कन्दधारिणीं। समग्रतत्त्वसागरं पारपारगहरां। शिवाप्रभासमुज्ज्वलां स्फुच्छशागशेखरां। ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां। महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां। सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुतां। अतर्क्यरोचिरुविजां विकारदोषवर्जितां। मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुच्चितां। नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां। सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां। सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं। शुभां पुष्पमालिनीं सुवर्णकल्पशाखिनीं। तमोन्धकारयामिनीं शिवस्वभावकामिनीं। सहस्रसूर्यराजिकां धनज्जयोग्रकारिकां। सुशुद्धकालकन्दला सुभृण्डवृन्दमज्जुलां। प्रजायिनीं प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रया च पार्वतीं। अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां। पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि माम्। ॐ ऐं बीजलिकां देवी पदयुग्मधरा परा। हृदयं पातु सा देवी कार्तिकेययुता। श्रीं ह्रीं हूं ऐं देवी परवस्या पातु सर्वदा। सर्वाङ्गं मे सदा पातु स्कन्दमाता पुत्रप्रदा। वाडवाडामृते हुं फट् बीजसमन्विता। उत्तरस्या तथाग्ने च वारुणे नैऋते अवतु। इन्द्राणी भैरवी चैव सिताङ्गी च संहारिणी। सर्वदा पातु मां देवी चान्यान्यासु हि दिक्षु वै। इति श्री स्कन्दमाता स्तोत्रम् एवं कवचं सम्पूर्णम्।